सत्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभूद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोत्तर एव च योगो योगविदाम्येकः प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमन् केशवः पुरुषोत्तमः सर्वशिवः सानुर्भूतानिर्विरोधयः सम्भवो भावनो भक्तः प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्मनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो वरप्रभुः विश्वकर्मा मनुस्सर्षा सविस्तरस्तविरो ध्रुवः अग्राध्यक्षाश्वतः कृष्णो रोहिताक्ष प्रदर्दनः प्रभूतश्रितपुत्ताम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञः कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजापवः संवत्सरो व्याळ प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्धा सिद्धिः सर्वाधिरच्युतः कपिलमेयात्मा सर्वयोगविनिष्कृतः वसुर्वसुमना सत्या समात्मा संवितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा वक्रुर्विश्वयोनिश्रुतिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वदिग्वानो विश्वक्सेनो जनार्दनः वेदो वेदविदुर्मिन्हो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षः प्रधानः चतुरात्मा चतुर्योगः चतुर्भुजः राजिष्णुं भोजनं भोक्ता सहिष्णुं जगदाभिजः आलभो विजयो जेता विश्वयोनिवसुः उपेन्द्रो वामनः प्रांशुरमोघशुचिरुर्जितः अतीन्द्रसङ्गः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाकलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्वितीः अनेद्वेषवपुः श्रीमानमेयात्मा महादृदृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचीर्घमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभा सुदभा पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहा सन्दाता सन्धिमान् शिरः अजो दुर्मर्षणश्चात्ता विच्युतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुरारदीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निरनिरोधरणीधरः सुप्रसाद प्रसन्नात्मा विश्वभुक् विभुः सत्कर्ता सत्कतः साधुर्जन्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टकृच्युतिः सिद्धार्था सिद्धसङ्कल्पा सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूप शिबिविष्टः प्रकाशनः ओजस्तेजोजुतिधरः प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रः चन्द्रांशुः अमृतांशुद्वभोपानो शशबिन्दुः औषधं जगतस्येतो सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पावनो नलः कामः कामतत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः व्यक्तरूपश्च सहस्रकिदनन्दजित् युष्टो विचित्रशिष्टेश्च शिखण्डेनो चोरुषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणदो वासवानुजः अपां निधिरधिष्ठानामप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः
वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारशूरशौरीजनेश्वरः अनुकूलश्च तावत्ता पद्मी पद्मनिवेक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भशरीरभृतो महद्विरुद्धो वृद्धात्मा महागरुडध्वजः अतुलशरभो भीमा समयज्ञो अविरहरि सर्वलक्षणलक्षण्यो लक्ष्मीवान्तमितिञ्जय विश्वरोहितो मार्गो एतद्दामोदरः सः महीधरो महाभागो वेगवानमिताचनः उद्भवक्षोभणो देवा श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थान संस्थानस्थानदो ध्रुवः परर्थिर्परमस्पर्शः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्रणमः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरतोक्षजा ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः योगो महामगः नक्षत्रनेमि नक्षत्री श्यामः समीहनः यज्ञैज्यो महेजश्च कृतं सत्रं सताङ्गति सर्वदक्षी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुकृतः सुमतः सूक्ष्मः सुघोषः सुखदः सुरुः मनोहरो जितक्रोधो वीरबाहुर्निदारणः स्वापनस्ववचो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकुद्धर्मकुत्कर्णी तदचक्षरमक्षरम् अभिज्ञाता सहस्रांशो विदाता कृतलक्षणः तपस्विनेमि सन्तस्तसिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरो उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्गोप्ता कपीन्द्रो भूरि दक्षिणः सोमपोमृतपः पुरुजित्पुरुतस्तमः विनयो जयः सत्यसन्धो दाचारः सर्वतां पति जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोंसकः अजो महामद्भाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मः त्रिविक्रमः महर्षि कपिलाचार्य कृतघ्नो मेदिनीपति त्रिपदश्रितशातक्षो महाशङ्कः कृताङ्गकृतम् महावराहो गोविन्दः सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षा पुष्पराक्षो महामनाः भगवान् भगवानन्दी वनमाली फलायुधः आदित्यो ज्योतिरादित्या सहिष्णुर्जतिगण्डपरशुर्गारुणो द्रविणप्रदा दिवसृक् सर्वदृग्वासो वाचस्पतिरयो निशः त्रिसामासामगस्साम निर्वाणं क्लेशतं विशकम् सन्न्यासकृतमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गशान्तिदसृष्टा कुमुदकुवलेशया गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता एव कृच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपति श्रीमताम्बरः श्रीधर्त्री च श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमान् लोकत्रयाश्रयः सप्तशृङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वतः चक्षुरणीचक्षाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिस्मारक्षितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमि महावीरः शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देशवपुर्विष्णुर्वीरो नन्दो धनञ्जयः
ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरणः महाक्रतुर्महायज्वा महायज्ञो महाहविः सव्यस्तवप्रियः स्तोत्रं स्तुते स्तोतारणप्रियः पूर्णपूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्णकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हरिः सत्कति सत्कति सत्ता सद्गोति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयाम्नः भूता वासो वासुदेवः सर्वासुनिलयो नरः गर्भः गर्भदो दृप्तो दुष्करोधापराजितः विश्वमूर्तिर्महामूर्तिर्दिष्टमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्तिशताननः एकोनैकः स वक्तव्यं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गस्पन्दनाङ्गलिः वीरः विषमशून्यो कृताशीरतलश्चलः लोकस्वामी त्रिलोकदृतो श्रीमेधामे यदोदन्य सत्यवेदातराधरः तेजो विशो द्युतिधरः सर्वशस्त्रवृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गजाग्रजः चतुर्मूर्ते चतुर्बाहुः चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुराभासो दुरार्यः शुभाङ्गो लोकसारङ्गः स्तुतन्तुस्तन्तवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दरः रत्ननाभः सुलोचनः अर्को बालकः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागेश्वरेश्वरः महारथो महाकर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृतांशो मृतपपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुधापनः यक्रोधो दुन्दरो शत्रुक्षाणो रान्द्रणिशूदनः सहस्रार्धी सप्तजिह्वा सप्तैका सप्तवाहनः अमोर्तिरनगो जिह्वो भयकृद्भयनाशनः अणुस्पृहस्पृशस्तूलो गुणाद्विद्गुणो महान् अदृतस्वदृतस्वास्य प्राङ्गं शोभंशवर्धनः भारमुत्पतितो योगी योगीशः सर्वकामदः आश्रमश्रवणक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेगो दण्डो दमयितातमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियारोहः प्रीतिवर्धनः विहाय सगतिर्ज्योति गुरुचिन्तितविष्णुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो ऋत उद्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदा मर्षि लोकाधिष्ठानवद्भुतः सनातनमः कपिलः कपिरव्ययः स्वस्ति स्वस्ति कृत्स्वस्ति स्वस्ति स्वस्ति दक्षिणः शब्दादिगः शब्दसः शिशिरशर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनं पर्यवस्थितः अनन्तरूपोऽनन्तश्रीजितमन्युर्भयापः चतुरश्लोकवीरात्मा विदुषो व्यादिशो दिशः अनादिर्भूभुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहासः प्रजागरः ऊर्ध्वगः सर्वदाचारः प्राणदः प्रणवप्रणः प्रमाणं प्राणनिलयं प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्म मृत्युजरातिगः पूर्ववत्सरः सारा सविता प्रतितामः यज्ञो यज्ञपतिर्यज्वा यज्ञान्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभृद्यज्ञसाधनः यज्ञान्तकृद्यज्ञ अन्नमन्नादयेव च आत्मयोनि स्वयं जातो वैखानः सामगायनः
देवकी नंदन सृष्टा क्षितिशपापनाशनः शङ्खवृन्दन्दकी चक्री शाम्रदण्डः गदाधरः प्रदाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति वनमाली गरीशाङ्गी शङ्की चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतो वनमाली गरीशाङ्गी शङ्की चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतो वनमाली गरीशाङ्गी शङ्की चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतो श्रीवासुदेवोऽभिरक्षतु ॐ नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेकप्रकीर्तितं यैदं शृणुया नित्यं यस्यापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धस्य शूद्रसुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी प्राप्नुयात् कामानवाप्नुयात् कामी प्रजाति चाप्नुयात् प्रजाम् भक्तिमान् सदोताय शुचिसत्त्वतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्तुमुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्थो मुच्येत पद्मापदः दुर्गाण्यतितरस्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यरुवासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेवभक्तानां जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं सवमधीयानं श्रद्धा भक्तिसमन्वितः युज्येतात्मसु कक्षाति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न समाश्चर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे कौसचन्द्रार्कनक्षत्राखं विशुः भूर्महोदधि वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयाक्षोरगराक्षसम् जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृति वासुदेवात्मकान्याहुः क्षेत्रज्ञ च सर्वागमानमाचारं कथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रवरच्युतः ऋषयपितरो देवा महाभूतानि सहगवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथगोद्वान्यनेकशः त्रीन् लोकान्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं सर्वं भगवतो विष्णुर्व्यासेन कीर्तितम् अटेति चेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमदं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नमः इति पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां त्राता भवजनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोत्रमिच्छति पाण्डव सोऽहमेकेन श्लोकेन सुत एव न संशयः सुत एव न संशय ॐ नमः इति व्यास उवाच वासनात् वासुदेवस्य वासितं मे जगत्त्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तु इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैर्नित्यं श्रोत्रमिच्छाम्यहं प्रभो
ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वराननौ नमः इति ब्रह्म उवाच नमो स्वनन्ताय सहस्रमूर्तये सहस्रपादाय शिरोरबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमो नमः इति संजय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्री विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच अनन्या चिन्तयन्तो मां ये जनं पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् पवित्राणाय साधूनां विनाशाय दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे आर्धाविषण्णाशिथिलाश्चवीका घोरेषु चव्यादिषु वर्तमानाः सङ्केत्य नारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तो कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सर्वं तस्मै नारायणाय समर्पयामि नारायणायेति समर्पयामि नारायणायेति समर्पयामि ಮೇಲೆ ಬೀಳ್ಬೇಡಿ.